अथ मूर्तिरहस्यम् ऋषिरुवाच ॐ नन्दा भगवती नामजा भविष्यति नन्दजा स्तुता सा पूजिता भक्त्या वशीकुर्याद्जगत्त्रयम् कनकोत्तमकान्तिः सा सुकान्ती कनकाम्बरा देवी कनकवर्णाभा कनकोत्तमभूषणा कमलाङ्कुशपाशाब्जी रलङ्कृतचतुर्भुजा इन्दिरा कमला लक्ष्मीः सा श्रीरुक्माम्बुजासना जारक्तदन्तिका नाम देवी प्रोक्ता मया नघ तस्याः स्वरूपं वक्ष्यामि शृणु सर्वभयापहम् रक्ताम्बरा रक्तवर्णा रक्तसर्वाङ्गभूषणा रक्तायुधा रक्तनेत्रा रक्तकेशातिभीषणा रक्ततीक्ष्णनखा रक्तदशना रक्तदन्तिका पतिं नारीबाणोरक्ता देवी भगतं भजेज्जनम् वसुधैव विशाला सा सुमेरुजुगलस्तनी दीर्घौ लम्बावती स्थूलौ तावतीव मनोहरौ कर्कशावती कान्तौ तौ सर्वानन्दोपयोनिधि भगतान् सम्पायये देवी सर्वकामदुघौस्तनौ खड्गं पात्रं च मुसलं लाङ्गलं च बिभर्ति सा आख्याता रक्तचामुण्डा देवी जोगेश्वरीति च अनया व्याप्तमखिलं जगत्स्थावरजङ्गमम् इमां च पूजयद्भक्त्या स व्याप्नोति चराचरम् भुक्त्वा भोगान् यथा कामं देवी सायुज्यमाप्नुयात् अधितेज इमं नित्यं रक्तदन्त्या वपुः स्तवम् त्वं सा परिचरे देवी पतिं प्रियमिवाङ्गना शाकम्भरी नीलवर्णा नीलोत्पलविलोचना गम्भीरनाभिस्त्रीबली विभूषिततनूदरी सुकर्कशसमतुङ्ग वृतपीनघनस्तनी मुष्टिं शीलीमुखापूर्णं कमलं कमलालया पुष्पपल्लवमूलादि फलाढ्य शाकसञ्चयम् काम्यानन्तरसेयुक्तं क्षत्रुणमृत्युभयापहम् कार्मुकं च स्फुरत्कान्ति बिभ्रति परमेश्वरी शाकम्भरी शताक्षी सा सैव दुर्गा प्रकीर्तिता विशोकादुष्टदमनी समनिदुरितापदाम् उमा गौरी सती चण्डी कालिका सा च पार्वती शाकम्भरीं स्तुवन्ध्यायन् जपन् सम्पूजयन् नमन् अक्षयमश्नुते शीघ्र मन्नपानामृतं फलम् भीमापि नीलवर्णा सा दंष्ट्रादशनभासुरा विशाललोचना नारी मृतपीनपयोधरा चन्द्रहंसः च डमरुं शिरः पात्रं च बिभ्रति एकवीरा कालरात्रिः शैवक्ता कामदा स्तुता तेजोमण्डलदुर्धर्षा भ्रामरी चित्रकान्तिभूत् चित्रानुलेपना देवी चित्राभरणभूषिता चित्रभ्रमरपाणिः सा महामारीति गीयते इत्येता मूर्तयो दिव्या जाख्याता वसुधाधिप जगन्मातुश्चण्डिकायाः कीर्तिता कामधेनवः इदं रहस्य परमं न वाच्यं कस्यचित् त्वया व्याख्यानं दिव्यमूर्तीनां भीष्टफलदायकं तस्मात् सर्वप्रयत्नेन देवीं जप निरन्तरम् सप्तजन्मार्जिते घोरे ब्रह्महत्या समैरपि पाठमात्रेण मन्त्राणां मुच्यते सर्वकील विषय
दिव्याध्यानं मया ख्यातं गुह्यात् गुह्यतरं महत् तस्मात् सर्वप्रयत्नेन सर्वकामफलप्रदम् एतस्वास्तु प्रसादेन सर्वमान्यो भविष्यसि सर्वरूपमयी देवी सर्वं देवीमयं जगत् अतो अहं विश्वरूपान्तां नमामि परमेश्वरीम् इति मूर्तिरहस्यं सम्पूर्णम्।